पठामः सन्धिः। सर्वप्रथम वयं जानीमः सन्धेः भेदत्रयं भवति। स्वरसन्धि, व्यञ्जनसन्धि, विसर्गसन्धि। एतेषां मध्ये अद्य वयं पठामः स्वरसन्धेः भेदाः। स्वरसन्धेः मुख्यरूपेण पञ्चभेदाः सन्ति। दीर्घसन्धि, गुणसन्धि, यणसन्धि, अयादिसन्धि, वृद्धिसन्धि। स्वरसन्धि, स्वरसन्धेः अपरं नाम अच सन्धि अपि अस्ति। अच सन्धि, अच किम्? अच किं नाम? तर्हि पश्यतु, अच प्रत्याहारः अस्ति। माहेश्वर सूत्राणि सन्ति किल 14। तेषां मध्ये एकः अच आगच्छति, अच प्रत्याहारः। अच प्रत्याहारस्य मध्ये ये वर्णाः आगच्छन्ति ते अत्र सन्ति। अ, इ, उ, रि, रि, ए, ओ, ऐ, औ। एते नववर्णाः अच प्रत्याहारे आगच्छन्ति। एतेषु वर्णेषु कयोश्चित् द्वयोः स्वरवर्णयोः मेलनेन यः विकारः आगच्छन्ति स एव स्वरसन्धिः कथ्यते। ज्ञातं? सन्धेः नाम मेलनम्। स्वरसन्धि, व्यञ्जनसन्धि, विसर्गसन्धि। यदा स्वरवर्णस्य मेलनं भवति, पूर्वे अपि स्वरः स्यात्, अपरे अपि स्वरः स्यात्, तदा द्वयोः वर्णयोः मेलनेन यः विकारः सः एव स्वरसन्धिः कथ्यते। ज्ञातं? स्वरसन्धेः मुख्यरूपेण पञ्चभेदाः भवन्ति। पञ्चभेदाः सन्ति स्वरसन्धेः। स्वरसन्धेः पश्यन्तु, अत्र लिखितमस्ति दीर्घसन्धि, गुणसन्धि, यणसन्धि, अयादिसन्धि, वृद्धिसन्धि। इदानीं वयं पठामः एतेषां वर्णानां कयोः अपि द्वयोः वर्णयोः मेलनेन सन्धि भवति। तत् नाम कोऽपि दीर्घः स्यात्, गुणः स्यात्, यणः स्यात्, वृद्धिः स्यात् वा अयादिः स्यात्। तर्हि वयं सर्वप्रथमं पश्यामः दीर्घसन्धि। दीर्घसन्धेः सूत्रम् अस्ति। किं नाम सूत्रम्? अकः सवर्णे दीर्घः। अकः सवर्णे किमस्ति? अकः सवर्णे दीर्घः। दीर्घः इत्युक्ते, अपि च यथा ह्रस्वः दीर्घः तु ज्ञातमेव। अत्र वयं पठामः दीर्घः। अकः सवर्णे दीर्घः, अर्थात् अकः सवर्णे दीर्घः स्यात् अचि परे। अकः किं? पुनः अक् प्रत्याहारे आगच्छति ये वर्णाः ते अत्र लिखितमस्ति। अ, इ, उ, रि, रि। अ, इ, उ, रि, रि। एते वर्णाः अक् प्रत्याहारे आगच्छन्ति। अक् प्रत्याहारस्य वर्णस्य पश्चात् यदि सवर्णः अक् स्यात्, सवर्णः किं? वयं जानीमः यस्य उच्चारण स्थान समानम् अस्ति तत् एव सवर्णः। यथा वयं पश्यामः सहोदरः, एकस्मात् उदरात् यथा उत्पन्नौ द्वौ शिशुः स्तः, ते उभौ परस्परं सहोदरौ कथ्यते। तथैव सवर्णः अपि वर्णे भवति। यस्य उच्चारण स्थान समानम् अस्ति तत् एव अ संयोगः अ। अत्र अवर्णस्य उच्चारणस्थानं कण्ठः अस्ति। कण्ठः अवर्णस्य अपि कण्ठः। तर्हि द्वयोः मेलनेन
स्वर संधि भवति तर्हि अत्र आ भवति दीर्घः। अ इ उ रि लृ इति ह्रस्ववर्णाः सन्ति। ह्रस्ववर्णस्य यदि समान स्वरवर्णः भवति, पश्यतु, यदि अ जोड़ इ किम एते ये दोनों वर्ण क्या सवर्ण है? नहीं है। अ वर्ण का उच्चारण स्थान है कंठ, ई का है तालु, तो दोनों सवर्ण नहीं हुए। इसीलिए कहते हैं कि अ के बाद यदि अ ही रहे, अ वर्णस्य पश्चात यदि अ स्यात् तर्हि आ भवति। यथा जय, जय, जय जोड़ अजय, अत्र किं भवति? जय, य अत्र कः स्वरवर्णः अन्ते अस्ति? अ। अत्रापि परे कः स्वरवर्णः? अ। उभयोः मेलनेन आ भवति। तर्हि किं भवति? जया जयः, जया जयः। अपरम् उदाहरणं लाभ अलाभ। किं भवति? लाभा लाभः, लाभा लाभः। अत्र किम्? अत्र आ दीर्घ संधि भवति। तथैव यदि स्ववर्णः स्वरः अ वर्णस्य पश्चात् यदि आ आगच्छति, यथा हिम जोड़ आलयः, तर्हि भवति किम्? अ अत्र अ, पुनः अत्र आ मेलनेन, द्वयोः वर्णयोः मेलनेन दीर्घ भवति आ। तर्हि अत्र भविष्यति हिमालयः, हिमालयः। तथैव यदि आ अस्ति, आ तत्पश्चात् यदि आ आगच्छति तर्हि द्वयोः मेलनेन आ एव भविष्यति। यथा विद्या, विद्या जोड़ आलयः, किं भविष्यति? अत्र किम्? अत्र आ, पुनः अत्र किं? पश्चात् कः वर्णः? आ। तर्हि द्वयोः मेलनेन किं भविष्यति? आ। तर्हि वयं पश्यामः विद्यालयः। तथैव ई वर्णस्य पश्चात् यदि ई वर्णः आगच्छति, ई वर्णस्य उच्चारणस्थानं किं? तालु। ई वर्णस्य उच्चारणस्थानं किं? तालु। उभौ वर्णौ सवर्णौ, उभौ सवर्णौ। यदि सवर्णः अच् प्रत्याहारः द्वयोः भवेत् तर्हि अत्र किं भविष्यति? ई। यथा मुनि जोड़ ईशः, मुनि जोड़ ईशः, किं भविष्यति? अत्र ई, अत्र दीर्घ ई, किं भविष्यति? मुनीशः। तथैव
एवमेव उ वर्णस्य पश्चात् यदि उ वर्णः आगच्छेत् तर्हि दीर्घसन्धि उ भविष्यति, दीर्घ उ भविष्यति। यथा भानु, अत्र किम् उ, अत्र किम् उ। उकारस्य उ वर्णस्य उच्चारणस्थानम् ओष्ठः, उ वर्णस्य उच्चारणस्थानम् ओष्ठः। तर्हि उभौ वर्णौ सवर्णौ हस्तः। यथा उपध्मानीयानाम् ओष्ठौ इति सूत्रेण अत्र उ वर्णस्य उच्चारणस्थानं किम् ओष्ठः, अत्रापि उपध्मानीयानाम् ओष्ठौ इति सूत्रेण अत्र उ अस्ति, तर्हि उ वर्णस्य उच्चारणस्थानम् ओष्ठौ। तर्हि द्वयोः वर्णयोः मेलनेन अत्र आगच्छति दीर्घ उ। यथा लघु जोड़ ऊर्मिः, ऊर्मिः किं भविष्यति लघूर्मि, लघूर्मिः। यथा दीर्घौ इति द्वयोः मेलनेन दीर्घौ एव भविष्यति। यथा दीर्घौ वधू उत्सवः किं भविष्यति, अत्र उ अस्ति, अत्रापि उ अस्ति, तर्हि द्वयोः मेलनेन दीर्घ उ भविष्यति। अत्र परिणामः भवेत् वधूत्सवः, वधूत्सवः। एवमेव री वर्णस्य पश्चात् यदि री वर्णः आगच्छति तर्हि भविष्यति री, दीर्घ री। यथा पितृ, पितृ संयोग जोड़ ऋणम्, ऋणम्। अत्र री अस्ति, ऋचुरसाणां मूर्धा, री इति वर्णस्य उच्चारणस्थानं मूर्धा, री इत्यस्य उच्चारणस्थानं मूर्धा। द्वयोः वर्णयोः मेलनेन दीर्घ री भविष्यति, तर्हि भविष्यति अत्र पितॄणाम्। ज्ञातम्? यदि समान स्वर वर्णः पूर्व पश्चात् यदि भवेत् तर्हि दीर्घ संधि भवति।